ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे। मम ध्वनि आयाति? जी, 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 प्रविशरण आया। वाचमव्यक्तां हिमकुन्देन्दुरोचिषा कदम्बमालां विप्राणाम् आपादत्तललम्बिनीम् अनाद्यन्तोपराधीन स्वाधीन भुवनत्रयः जयत्यविरतो व्याप्तविश्वः कालो विनायकः। रामन्ते रामचना। नारायण। तस्य रामचंद्र महाभागा प्रयोगक्रमदीपिकायाः विवरणप्रयोगक्रमदीपिकायाः रचयिता क्वचित् तु केशवः इति लिखितं, क्वचित् अटलानन्दसरस्वती इति लिखितं। तो मन्ये प्रयोगक्रमदीपिका प्रयोगक्रमदीपिका इति कश्चित् पृथक् ग्रन्थः वर्तते। अद्य प्रयोगक्रमदीपिकायाः ततोऽङ्गावर्णनम् अङ्गावरणम् आह। यः कियत् पठितम् आसीत् भवता स्मर्यते पंडितजी? जी, जी, रामचना। यो त्रयप्रकाराः कारणं वर्तते। एकः भोगः, केवलम् एकः भोगामोक्षम्, एकः केवलं अधिकारिणः जी, जी, स्वामी। बनारसमीनाः सन् नारायण सः नव त्रिविधा अधिकारिणः सन्ति। सम्बन्धश्चतुर्प्रोक्तम्। अभिधेयः अर्थात् विषयः आसीत् ये किं स्थूल सूक्ष्म कारण सामान्यम्। इदानीम् अस्य अद्य किम् अध्येयम्? त्रिमूर्तिः। ये क्षीरसागरे ब्रह्मा विष्णु रुद्र ये त्रिदेवताः क्षीरसागरं प्राप्नुवन्ति। ये क्षीरसागरं सम्प्राप्य प्रथमविभागे आसीत्। क्षीरसागरं सम्प्राप्य तत्र क्षीरसागरवर्णनं वर्तते। क्षीरसागरस्य पारमार्थिको तत्र अर्थः किं भवति? क्षीरसागरे क्षीरसागरं सागरः भवति शुद्धान्तःकरणम्। अथा भगवन् ब्रह्महरीश्वराख्या इति तु व्याख्यातम्। इदानीं ब्रह्मादीनां स्वरूपनिष्पत्तिं ब्रह्मादीनां स्वनिष्पत्तिं कृत्यं प्रति जिज्ञासा। तत्र परमकारणत्वं भगवत्याः शारदाम्बिकायाः एव परमं कारणत्वम्। एतेषां तु कारणत्वमेव इति इत्यपि अस्माभिरधीतम्। इदानीं भवति मूर्त्याभासः। मूर्त्याभासः इदं पठ्यताम्। समन्त्रजापि टेस्ट संख्या का वर्तते। नवमपटलस्य सर्वान्ते प्रयोगक्रमदीपिकायाः प्रथमपटलो। प्रयोगक्रमदीपिकायाः प्रथमः पटलः। टेस्ट संख्या। पृष्ठसङ्ख्या इदानीं वदामि।
पृष्ठसंख्या भवति 70,000 चत्वारिं चतुस्त्रिंशत् अधिक चतुःशत अधिक चतुस्त्रिंशत् त्रिचत्वारिंशत् न चतुस्त्रिंशत् ते विचिन्तयति त्रिदशाधिकारं प्रथमपटलस्य इतः इतः पठ्यतां किञ्चित् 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 या अस्माभिः अस्य अर्थान्तरूह कस्य शैव वैष्णव और ब्रह्म शैव विष्णु मूले कारणोपेदेरिति नित्यः सङ्घातः इत्यस्मात् अपि पूर्वं पठितम् आसीत् ह्यः तस्य ये रेकार्ड् इति न भवति स्म अत एव वयं तत्र बहु अवधानपूर्वकं न अधिकृतमस्माभिः ते विचिन्तयति त्रिविधस्याधिकारणो विरम्यतां किञ्चित् विरम्यताम् प्रथमपटलस्य चतुःशततमः पृष्ठः उद्घाट्यते चतुःशततमे पृष्ठे पुरुषोपानिहो बहाता नारायण नारायण रामसलाई में आवाज न प्राप्त किं रामसलाई महाभागा मार्गे सन्ति मार्गे अच्छा अच्छा देहल्यां प्रति क्या गच्छन् अच्छा जी सूक्ष्मं वरकं दर्शयति परतत्त्वस्य उदासीनदशायां वाचकम् अनुत्तरम् अकारः अजो अकारस्य इति तत्र प्रणवात्मकत्वम् और एतेषां मकारोकार मकारात्मकत्वं तत् अस्माभिः तद्दिनम् अधीतम् स्वनिष्पत्तिश्च कृत्यञ्च ते विचिन्त्य समाविदन् वक्तारमजमव्यक्तम् अरूपं वायिनं विभुम् त्रिदेवाः प्रधानादभवन्नाख्या गुणप्रभिन्ना इति पदैः विशिष्टकुले प्रसूता गर्भाधान जातकर्म नामकरणादि संस्कार विशिष्टा गुणिनो जगदुपकारका वक्ष्यमाण विद्यास्व अधिकारिणः इति विद्यास्तुति कृता अवबुद्ध्याः अत्र त्रिविधा हि अधिकारिणः सन्ति तत्तु सामान्य किन्तु ये उत्तमाधिकारिणः यत्र प्रधानाधिकारिणः यदा उपनिषत्तु प्रोक्तं यत्र क्वापि ब्राह्मणानाम् उल्लेखः वर्तते ब्राह्मणो निर्वेदमायात् ब्राह्मणः निर्वेदमायात् ब्राह्मणाः विदिशन्ति प्रज्ञां कुर्वीत ब्राह्मणः तत्र ब्राह्मण इति पदेन किं वर्णविशेषः यद्वा सर्वेषां तत्र मुख्यत्वात् ब्राह्मणस्य अधिकारः एवमेव अत्र अधिकारीषु भवन्ति केचन सन्ति बुभुक्षवः केचन मुमुक्षवः केचन भोगं मोक्षं च भोगम् इच्छन्ति मोक्षं च इच्छन्ति तेषु अन्यतमः कः तत्र सर्वाधिका भवति मुमुक्षुः मुमुक्षुः कः भवितुं शक्नोति प्रधानादभवन्नाख्या गुणप्रभिन्ना इति पदैः विशिष्टकुले प्रसूताः ये विशिष्टकुले प्रसूता नाम ये यथा कर्मणि निष्कारणो षडङ्गो वेदोऽत्वेश्च ब्राह्मणेन विशिष्टकुले प्रसूताः ये केवलं जन्मना एव ये केवलं मोक्षाय एव समुत्पन्नाः आत्यन्तिकपुरुषार्थाय यतमानाः ये सन्ति ते भवन्ति विशिष्टाकुलाः विशिष्टकुले समुत्पन्नाः तो विशिष्टकुले समुत्पन्नाः यद् ब्राह्मणानाम् अयं धर्मः यद् विष्णुर्लिङ्गधारणं यद्वा अन्यत्र प्रोक्तं ब्राह्मणस्य हि देहो यं क्षुत्रकामाय न्येष्यते कृच्छ्राय तपसे चेय प्रीतानन्तसुखाय च
इति श्रीमद्भागवते लिखितं ब्राह्मणस्य एव अत्र मुख्यत्वं वर्तते विशिष्टकुले ब्राह्मणानां क्वचित् तु विशिष्टानां अथवा योगिनामेव कुले भवति धीमताम् अथवा योगिनामेव कुले भवति धीमताम् और ईदृशानां धीमतां योगिनां कुले योगभ्रष्टो विजायते तद्भवति विशिष्टकुले जातः विशिष्टकुले समुत्पन्नः। प्रधान अच्छा विशिष्ट कुले प्रसूता गर्भाधान जात कर्म नामकरणादि संस्कार विशिष्टा गुणिनः तेषां संस्काराः विशिष्ट कुले जातत्वात् जाते जाते नैव तेषां वैशिष्ट्यं जातं तत्र गुणाधान दोषापनयनं भवति संस्कारादिभ्यः तत्र गर्भाधानम् आरभ्य यतो हि उपनिषदभागस्य ब्रह्मकाण्डस्य परिशेषित्वं स्वीक्रियते आगमाः आगमशास्त्रं ब्रह्मकाण्डस्य अस्य परिशिष्टो भागः आगमशास्त्रं तो तत्र आगमशास्त्रस्य ब्रह्मकाण्डे समर्पकत्वेन आगमशास्त्रस्य ये उपनिषत् संस्कार पर्यन्तेभ्यः दीक्षिता एवं अस्य सम्यक् ऊहा भवति गुणिनो जगदुपकारकाः तत्र जातकर्म नामकरणादि संस्कार विशिष्टाः उपनिषत्सु वर्तते तदभावाभिलापात् च संस्कार परामर्शात् तदभावाभिलापात् च अत्र संस्कार इत्यनेन प्रायशः जनेभ्यः सावित्र्यजन्म एव स्वीक्रियते किन्तु अत्र वस्तुतः विद्यायाम् अधिकारः भवति उपनिषद संस्कारानन्तरम् उपनिषत् पर्यन्तानां संस्कारभिः संस्कृतस्य एव भवति अत्र उपनिषत्सु और भङ्ग्या उपनिषद प्रक्रियाणाम् आगमिक पर्यायेषु अधिकारः अतएव प्रोक्तं ते जगदुपकारकाः तत्र जगदुपकारकानाम् आत्मनः कृते ये स्वभावतः एव स्वतस्तु निष्कारणो षडङ्गो वेदो ध्येयोज्ञश्च जगदाम् उपकाराय परोपकाराय सतां विभूतयः येषाम् अध्ययनाध्यापनम् और येषां किं भवति संस्कारादि व्यापारः तत्सर्वं परेषाम् उपकाराय भवति अत एव जगदुपकारकः परेषाम् उपकाराय जगदुपकारकः वक्ष्यमाणविद्यासु अधिकारिणः इति विद्यास्ति तद्बोधव्या वक्ष्यमाणविद्या भवति विद्या हिरण्यगर्भविषया विद्या अस्माभिः तत्र प्रोक्तं तपश्रद्धे ये युवोषत्यरण्ये शान्तादान्तः भैक्षचर्यं चरन्तः तेषामसो विरजो ब्रह्मलोको नियेषु जिह्मम् अनृतं न माया जिह्म अनृत माया इत्यादिभिः रहिताः ये शान्तादान्ताः विद्वांसः वानप्रस्थाः तपश्रद्धे ये युवोषत्यरण्ये वानप्रस्थप्रकृतिकाः तेषां कृते ते भवन्ति विद्यायाम् अधिकारः विद्यायाः परमं प्रयोजनं मोक्षः सत्या मुक्ति इत्यस्य स्वात्मभेदेन आत्मनः प्रत्यभिज्ञानं परम्परया हिरण्यगर्भ तत्र विद्या देव किं सूर्यमार्गेण देवलोकप्रतिपत्तिकरः ते भवन्ति अत्र अस्मिन् विद्यायाम् और भङ्ग्या वक्ष्यमाणविद्यायाम् अस्मिन् आसमन्तात् यत् ये विद्यायां ते सर्वे अधिकारी ते भवन्ति मुख्याधिकारिणः अन्येषां परम्परया ये कश्चित् अन्नधनादिविधौ विकलाः तस्य श्रीसूक्त पुरुषसूक्त इत्यादि अनुष्ठानेन दारिद्र्यापकरणेन तत्र परम्परया समर्पकत्वं निर्वाह्याभावे तस्य ये किं भवति अन्नदमन्त्रेण अन्नदमन्त्रेण यद्वा अन्नपूर्णायाः उपासनया तेषां तत् व्यवधानप्रतिबन्धादिनिराकरणपूर्वकं परम्परया समर्पकत्वं भवति। रोगनम जी जी पामचरण अच्छा तो अत्र एकः मूर्त्याभास इति लिखितं भागवते तु एवं लिखितं श्रीमद्भागवते यदानीं भगवान् ब्रह्मा
तत्र ब्रह्माणं पाणिग्राहिकतया पाणिं गृहीत्वा हस्तं गृहीत्वा भगवान् श्रीहरिः तत्र अव्यक्तात् परं पारं नीत्वा तं स्वतत्त्वं ज्ञापयति। अहं भवान् चान्यस्त्वं त्वमेव न ये किं वर्तते अहमेवासमेवाग्रे नान्यत् सतसतः परं ये किं वर्तते जी न ये दन्ये सर्वाजी सन्ति ये भागवतस्य लीलावती। हाँ, धीरे भरद्वाज अहमेवासमेवाग्रे नान्यत् सतसतः परं यदेदच्चेदा भाव तीर्थम तनु विद्या भाषा आत्मा। तो भागवते एवं रूपकम वर्तते चतुर्भुजा भगवान श्रीहरि आविर्भवति हिरण्यगर्भं ब्रह्मांडं करेण गृहीत्वा और तम अव्यक्तात् परं पारं नीत्वा तत्र स्वकीयं तत्त्वं ज्ञापयति। किन्तु अत्र मूर्त्याभासेन तत्र भगवतः ये रूपकल्पना ब्रह्मणः रूपकल्पना इति शास्त्रेषु लिखितम्। उपासकानां कार्यार्थं ब्रह्मणः रूपकल्पना निराकारस्य ब्रह्मणः यद् रूपादिकं रूपादि आसादनं भवति तत् तेषां सौकर्याय भवति। मन्दानां ये निराकारं निर्गुणं सम्यक् ऊहितुं न शक्नुवन्ति तेषां उपकाराय भगवतः मुक्तिः भवति। तो मूर्तिरेव न भवति तत्र मूर्त्याभासः भवति। तत्र निरवयवत्वे बाधा आयास्यति। यत्किमपि मूर्तं तत्सर्वं सावयवम्। अतएव मूर्तिः यदि सावयवत्वं यदि मूर्तत्वं तर्हि सावयवत्वं मूर्तत्वे सति सावयवत्वं तन्नेष्टम्। अतएव मूर्तत्वं नाम मूर्त्याभासत्वम्। तत्र भगवता ये अस्य केशवेन यद्वा अटलानन्दनाथेन मूर्ति इति मूर्त्याभासः इत्यस्य एवम् अर्थः कृतम्। मूर्त्यपवाद मंत्रस्त्विति मूर्त्यारोपः स कश्चिद्रूपे सामान्यादि आरोपतः सर्वेश्वरादि संभवस्तधानात् केवलता च तदपवादः। इहापि अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्चति इति नयम् अनुसृत्य स्थूल सूक्ष्म कारण यद्वा ब्रह्मा विष्णु रुद्र एतेषाम् आरोपितत्वम् और एतेषाम् अपवादे कृते सति सर्वेश्वरस्य किं भवति एषाम् अध्यारोपः और एतेषाम् अपवादः। सर्वेश्वरादि संभवस्तद्धानात् केवलता च तदपवादः। निरवध्य गुणाय निर्गुणाय इति गुणांशापवादः। अत्र एतावता केवलता तदपवादः और द्वितीयः अपवादः भवति गुणांशापवादः। निरवध्य निर्गुणाय सदादि गुणानां आरोपितत्वम् आरोपितत्वे सति एषां व्यावर्तनेन शेषित्वं यद् भवति तत्र गुणांशापवादः। अशरीर्यादि हाँ जी वेदान्ते यत् अपवादः वर्तते तद् भिन्नः वर्तते वा अयम् अपवादः? केवलम् अपवादः नहि अपवादः अध्यारोपानन्तरम् अपवादः भवति। जी जी यथा बीजगणिते भवति कस्यचित् यदि व्याजादीनां व्याज भवति चक्रवृद्धि व्याज प्रवृत्तिः एतान् गणयितुं सर्वादौ क्रियते कि सर्वादौ ककारः एकशतो वा एवं मन्यते तद्भवति अध्यारोपः। जी पश्चात् गणिते सति यतस्य वास्तविकं यदानीं यस्य वास्तविकं तस्य संख्या प्राप्यते पूर्वतरस्य अपवादः वर्तते। जी मूलधनं का इति भवितुं न शक्नोति। मूलधनम् एवं तत्र एवं भाव्यतां यद् मूलधनं का तो का इति तु संख्या नास्ति। इदानीं ककारस्य मूल्यं प्राप्यते गणनया तो तदानीं ककारस्य अपवादः भवति। जी स्वामीचरण आरोपितस्य ककारस्य यथार्थसंख्यायाः अधिगतौ अपवादः भवति। एवं वेदान्ते केवलम् अपवादमात्रं तु तत्र केवलम् अपवादः निराकरण इति अर्थे भवति।
अपवादः अपोहनं तत्र अध्यारोपपूर्व यत् अध्यारोपितं तस्यैव अपवादः अत्र निरवध्यनिर्गुणाय इति युक्त्या निरवध्य तत्र गुणानां सावध्यत्वं वर्तते सगुणसत्त्वस्यापि सावध्यत्वं कथं सावध्यत्वं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघः तत्र सुखेन बध्नाति बन्धतत्त्वसामान्यात् सतोगुणस्य अपि सावध्यत्वम् अतएव निरवध्य निर्गुणाय तो तत्र सावध्यं त्रिसृषु एव गुणेषु सावध्यत्वम् आरोप्य त्रिसॄणां गुणानाम् अपवादे कृते सति किं किम् अवशिष्यते निर्गुणः स्पष्टं भवति न वा जी स्वामीचरणः स्पष्टं। तो तद्वत् प्रथमे किं किम् आरोपितं किञ्च भागवते एकः श्लोकः स्मर्यते भवतः कः श्लोकः? आविधत्ते विधत्ते मा विकल्प्या पूयते च त्वत् जी ये अपवादः अपोह एव भवति जी स्वामीचरण। किं विधत्ते किमाचष्टे किं विकल्प्या विपोहयेत् मा विधत्ते विधत्ते मां विकल्प्या पूयते त्वहम् जी माया मात्रमनुप्यान्ते प्रतिषिध्य प्रसीदते प्रसीदतु। जी श्रीमद्भागवते वादन्यायः तत्रापि वर्तते जी स्वामीचरण। तदपवादः अच्छा त्रिविधा अपवादः एकस्तु अपवादः जातः गुणांशापवादः प्रथमः जातः मूर्त्यापवादः किं ब्रह्म विष्णु रुद्र सर्वेश्वरः तत्र सर्वेश्वरे ब्रह्म विष्णु रुद्रत्वं तत्तत् जगज्जन्मादि उपाधि भेदेन सर्वेश्वरे त्रिविधत्वं परिकल्प्य एतान् पोह्य सर्वेश्वरे तत्र भवति रूढिः अत एव भवति मूर्त्यापवादः द्वितीयः भवति गुणापवादः तृतीयः भवति द्वितीयः भवति गुणांशापवादः तृतीयः भवति अशरीर्य आशरीराय इति शरीरांशस्य अपवादः अशीर्य आशरीराय शरीरांशस्य इत्यादि प्रतिपत्तव्यम् तत्र शरीरत्वं स्थूलसूक्ष्मकारणादिशरीरम् एतान् अपोह्य एतेषाम् अपवादपूर्वकम् अध्यारोपितानां शरीराणाम् अपवादेन भवति अशरीरे इति सपर्यगा किं वर्तते सपर्यगा शुक्रमकायम् उपनिषत्सु अकाय इति सपर्यगा शुक्रमकायमप्रणमस्माविरग्शुद्धमपापवित्तं कविर्मनीषी परिभू स्वयंभूर्याधा तथ्यतो वरदा यदथा शाश्वतीत्यः समाप्यः अत्र अकाय इति पदेन अप्राणो ह्यमनो शुभ्रः तत्र अप्राणो ह्यमनः शुभ्रः इत्यमन प्राण काय मन प्राण इत्यादीन् आरोप्य एतेषाम् अपवादे कृते सति अशरीरित्वम् अवशिष्यते इदानीं प्राक्प्रतिज्ञातां विद्यास्तुतिमलिकारिविशेषेण सह दर्शयति प्रधानात् अभवन् इत्यादि अस्मिन् प्रयोगं दीपिकायाम् आदौ मूलम् अद्य भगवत्पाद प्रणीतं प्रपञ्चसारः तदनन्तरं विवरणकारमतं यतो हि व्याख्या प्रयोगक्रमदीपिका वस्तुतः विवरणकारस्य ये विवरणस्य प्रपञ्चसारविवरणस्य एव व्याख्यानं वर्तते टिप्पणं वर्तते तो अस्य दीपिका सदृशं प्रयोगं दीपिका भवति दीपिका इति मूलं तस्य भाष्यं तस्य दीपिका इति क्रमेण यावत् तर्हि एव अस्माभिः पुनः एकवारम् अस्माभिः अधीतं जी स्वामीचरण। भाष्यं तस्य पद्मपादभाष्यम् अधीतं विवरणम् अधीतं तदनन्तरं ये प्रयोगं दीपिकायां पौर्वापर्यसङ्गतिः पदपदार्थयोः अत्र सङ्गतिः सम्यक् अध्येतुं शक्यते विद्यानां महतत्वम् अपि अनेनाधिकारिविशेषेण लभ्यते विद्यानां महत्त्वम् अपि यदि किं गुणादिगैः गृहीतो धर्मः प्रचयं गमिष्यति येन केनचित् आलिकेन नापितेन सर्वेण यत्किमपि प्राप्तं तेन विद्याया अपकर्ष एव तावत् स्यात् उत्तमाधिकारिभिः एवम् अग्रे वक्ष्यमाण यदा अस्माभिः मूले पठितं तादृशे कुलीनेभ्यः गुणविशिष्टेभ्यः संस्कृतेभ्यः यदि विद्या अधिगम्यते विद्यायाम् अधिकारः हृदये प्रवीति
तेन विद्यायाः माहात्म्यम् उच्छ्रियते। किंच प्रभादयोपि हेतनमन्त्रदेवता भवनादिभिरेव सुसमीहितं लेविरे किमुच्यते महाभाग्यमासाम् इति। तत्र त्रिदेवानाम् अग्रे वक्ष्यमाणे ते अस्माभिः तत्र अधीतं यत् त्रिदेवाः क्षीरसागरस्य सन्निकटे सन्निकटं प्राप्नुवन्ति। एतेषां एतन्मन्त्रदेवता भावनादिभिः स्वसमीहितं प्राप्तं ब्रह्मादिभ्यः लेभिरे किमुच्यते महाभाग्यं मासाम् इति। ब्रह्मादीनामपि तत्र महाभाग्यत्वम् अथवा ब्रह्मादयः अपि महाभागाः जाता एतेषां विद्यायाः आसादनेन। तो अनेन किं सूच्यते? विद्यायाः स्तुतिर्भवति। विद्या यदा उपनिषत्सु वर्तते प्रकरणमिदं विद्यायाः स्तुत्यर्थम्। किंच अधिकारी उत्पत्तिरपि इह सूच्यते। विद्यायाः तु उच्यते मयि विद्यायाः अत्र महत्त्वं सूचितं, किन्तु अधिकारीणाम् उत्पत्तिः अपि सूचिता। अत्र अधिकारिणाम् अधिकारगौरवादेव भवति विद्यायाः महत्ता। गुणादिभिर्गृहीतो प्रचयं गमिष्यति इति। यदि गुणादिकैः आसाद्यते तर्हि एव विद्यायाः साफल्यं। प्रलयावसाने प्रधानादभवन्। प्रलयावसाने अर्थात् प्राक्तनप्रलयावसाने पुनः शिक्षोन्मेष आरम्भदशायां किमभूत्? महत्तत्वम्। प्रलयावसाने प्रधानादभवन्। प्रधानात् महत्, अव्यक्तात् महत्, महतः महत्त्वमेव प्रधानं। प्रलयः प्राक्तनदेहक्षयकाले। अत्र प्राक्तनदेहक्षयकाले व्यष्टिप्रसङ्गे तु प्राक्तनदेहस्थूलादिदेहानां क्षयकाले। तदनन्तरं पुनः मन्त्रात्मकं वर्णात्मकं मन्त्रात्मकः वर्णात्मकः विग्रहः आसाद्यते। तो पुरा देह अर्थात् स्थूल पंचीकृत पंचमहाभूतानां प्रविलयकाले इत्यस्य अर्थः सम्यक् अत्र लगत्। तदा यत्र स आत्मा सकर्मा पूर्वयुक्तः स्थितः तत्तद्देवता तत्त्वं प्रधानम्। किं नाम प्रधानं? यदा तत्र स आत्मा सकर्मा पूर्वयुक्तः स्थितः। आत्मना अत्र आत्मा व्यष्टि हिरण्यगर्भ इति व्यष्टि व्यष्टि इति अभिप्रायेण, विराट् इति अभिप्रायेण सकर्मा पूर्वोक्तनेन यद्वा व्यष्टि न व्यष्टि जीवात् जीवम् अपेक्ष्य सकर्मा पूर्वयुक्तः कर्मणा सह यत् पूर्व कृतेन अर्थात् प्रलयस्य पूर्वं या इदानीं सृष्टिः आसीत् प्रलयात् पूर्वं तदानीं कृतेभ्यः कर्मेभ्यः युक्तः स्थितः स प्राक्तनदेहकालक्षयः। यदा यत्र स आत्मा सर्वकर्मा युक्तः स्थितः तद्देवता तत्त्वं प्रधानं। तस्य तत् देवता तत्त्वं तस्य आत्मनः प्रधानं। तदुद्भवः पितृमातृसम्बन्धद्वारा विशिष्टकार्यकरणसङ्घातेन उत्पत्तिः। अत्र व्यष्टिजीवम् अपेक्षा आत्मा इति पदम् उक्तम्। आदौ कर्मप्रसङ्गात् कलयति कलुषं मातृकुक्षौ स्थितं मां किं वर्तते भवि विण्मुद्रा मेद्य मध्ये व्यथयति नितरां जाठरो जातवेदः। नाना रोगादि दुःखाद रुदन परवशः शंकरं न स्मरामि क्षन्तव्यो मे स्मराध शिव शिव शिवो हे महादेवशम्। तेषां सतो असाधारणत्वम् उक्तम्। गुणप्रभिन्ना इति विनय कारुण्यादिगुणैर् इतरेभ्यो अत्यन्तभेदः उक्तः। अत्र गुणप्रभन्न इति अनेन कदाचित् त्रिगुणानां सत्त्वरजतम इत्यादीनां विभ्रमः मा भवतु इति कृत्वा विनयकारुण्यादिगुणैर् इतरेभ्यः अत्यन्तभेदः उक्तः। विनयकारुण्यादि किं? विप्राणां विनयो येषा शमप्राकृत उच्यते दमप्रकृतान्तत्वात् एवं विद्वान् शमं व्रजे। विनयः कारुण्यम् इत्यादि गुणेभ्यः अन्येभ्यः विजिगीषादि इत्यादि गुणेभ्यः अत्र वैशिष्ट्यं वर्तते। जगतो अस्ति अस्य इत्येवं विराडात्मा प्रत्यक्षतो उपस्थिता देवता उच्यते। तस्य सृष्टि स्थिति क्षया स्वात्मनिन्यास जपयोग लक्षणा एव।
न्यासजपयोगलक्षणा सृष्टिस्थिति क्षयाः तत्र न्यासप्रकरणे यद् मातृकान्यासे चतुर्विधमातृकान्यासे सृष्टिन्यासः स्थितिन्यासः संहारन्यासः इत्यादीनां प्रसंगे पूर्वम् अस्य मीमांसा जाता। स्वात्मनिन्यासजपयोगलक्षणा एव तेषु प्राधान्यतो निविष्टचेताः। निविष्टचेताः अर्थात् सृष्टिस्थितिक्षयस्पष्टनिविष्टचेता। अत्र यस्न विवरण प्रयोगक्रमदीपिकाकारेण न्यास सृष्टिस्थिति न्यास इति एव ब्रह्मादिभ्यः अपि क्रियते। एवमपि संगतिः ब्रह्महरि ईश्वराख्येभ्यः महत्तत्वाद् उत्पन्नेभ्यः अपि एवं न्यासादिकं क्रियते। तेषु प्राधान्यतो निविष्टचेताः। यदुक्तं न्यसेत न्यासप्रिय इति तत्र देवता न्यासादीनां प्रयोजनं दिव्यत्व सम्पादनं भवति। ईश्वर व्यतिरिक्त ईश्वर अनीश्वर गुणानां तत्र संहारः भवति। एवं न्यासादिकं ब्रह्मादिभ्यः यद्वा ब्रह्मा न्यासादिषु न्यासादिभ्यः साधकशरीरे ब्रह्म विष्णु रुद्र इत्यादीनाम् आधानं भवति। प्रधानादेवं त्रिविधोऽधिकारी संतपत्यते तावदिति ग्रन्थकृतो अभिप्रायः। तो त्रिविधो अधिकारी ब्रह्मात्मकः विष्णुत्मकः रुद्रात्मकः अधिकारी समुपपद्यते। तो ग्रन्थकृतः एवं अभिप्रायः वर्तते इति प्रपञ्च इति प्रयोगक्रमदीपिकाकारः ते विचिन्त्य। अच्छा जी। तुति किमकुर्वन्नित्याकाङ्क्षायां तदुदिक्रान्तं वदन् अज्ञत्वादपि न तेषां परमकारणत्वं इत्याह स्वनिष्पत्तिः। निविष्टचेताः निष्पद्यते तस्माद् इति उपादानं निष्पत्तिः निमित्तार्थश्च शब्दः कृत्यं च इति च शब्दः स्वरूपार्थः। इति चकारस्य अत्र निमित्तार्थः चकारः निमित्तार्थम् अपि भवति। चकारार्थः क्या इति भोवी जी? जी स्वामी जी। चकारः चकारार्थः चार्थे द्वन्द्वः। अस्य अग्रिमं सूत्रम् उपचयापचय जी अपचय अन्वाह यस्य वृत्तेन स्मर्यते चकारार्थः। ना स्वामी जी। अच्छा, ये चार्थे द्वन्द्वः द्वन्द्व समासे चकारे चार्थे चकारस्य कति अर्थाः भवन्ति? तेषु अत्र निष्पत्तिरपि अर्थः वर्तते। निमित्तार्थश्च च शब्दः कृत्यं चेति च शब्दः स्वरूपार्थः। ते विचिन्त्याज्ञत्वेन स्वयं निर्णेतुम् अशक्ता गुणसाम्योपाधिं मायिनं वक्तारं समाविदन् इत्यर्थः। तस्य निर्णयसामर्थ्ये मूर्तिवैलक्षण्यं हेतुमः अज अजत्वे हेतुरव्यक्तम् अरूपत्वं तत्र त्रिविधस्य अस्य अधिकारिणो व्यवहारदशायां निजनिमित्तादिविचारयोगोऽपि सूचितः। येषां त्रिविधानाम् अधिकारिणां व्यवहारदशायां निजनिमित्तादिविचारयोगः अपि भवति। स्वस्वरूपविश्रान्तिः तावत् परमपुरुषार्थः। नित्यत्वे स्वमेव तत्त्वं स्वरूपम्। तत्र आत्मनः नित्यत्वं यदानीम् एभ्यः त्रिविधेभ्यः अधिकारिभ्यः आत्मनः नित्यत्वं यदानीं ज्ञायते तदानीं ते तेषां स्वरूपविश्रान्तिर्भवति। तेषाम् अनित्यत्वे तु यतः सोत्पत्तिस्तदेव स्वरूपम्। नित्यत्वे ब्रह्मणः जगत्सृष्टत्वं विष्णोश्च पालकत्वं और रुद्रस्य संहारकत्वं तच्चिराय न भवति। अनित्यत्वे तु यतः सोत्पत्तिः तदैव स्वरूपम्। यदि अनित्यत्वं ब्रह्मादीनां विवेक्षया तु अनित्यत्वं भवति न वा? किं वर्तते सहस्रेषु अहर्ब्रह्माण उच्यते पितामह सहस्रेण विष्णोस्तु घटिका स्मृता। एक सहस्र पितामहानां ब्रह्माणां परिवर्तने सति एकस्मिन् विष्णोः एकस्मिन् घटिकायाम् एक सहस्र ब्रह्माणः परिवर्त्यन्ते।
तो तेषां नित्यत्वं कुतस्मात् स्यात्? ब्रह्मणः नित्यत्वं न भवति। यदि नित्यत्वम् अनित्यत्वे तु यदा सूत्पत्तिः तदेव स्वरूपं स्वनिष्पत्त्या विचारोपपत्तिः। तो नित्यत्वे स्वयमेव तत्त्वं स्वरूपं। यदि नित्यत्वपक्षे ब्रह्मादीनां स्वरूपस्थितिः स्वरूपं स्वरूपनिष्पत्तिः स्वरूपे स्थितिरेव नित्यत्वं तत्र ब्रह्मादीनां कश्चित् प्रसङ्गः एव नास्ति ब्रह्मा विष्णुरुद्र इत्यादीनां। यदि येषाम् अनित्यत्वं तो यतः सोत्पत्तिः तदेव स्वरूपम्। यदि ब्रह्मणः एकस्मिन् घटिकायां विष्णोरेकस्मिन् घटिकायाम् एकसहस्रब्रह्माणः परिवर्त्यन्ते तो तत्र ततः एव एतेषाम् उत्पत्तिः इति सिद्ध्यते। गुणसाम्योपाधिकम् अविधान निबन्धनत्वम् उक्तम्। मायी अभिधानं मायी अविधान निबन्धनम् उक्तम्। गुणसाम्योपाधिः गुणस्वाम्योपाधिग्रहणं च गुणसामान्यरूपस्य सर्वेश्वरस्य ग्रहणात्। सर्वेश्वरः तत्र पुरा अपवाद अध्यारोपापवादेन सर्वेश्वरः भवति त्रिगुणातीतः। तो तस्य गुणसामान्यरूपस्य सर्वेश्वरस्य ग्रहणं भवति। गुणसाम्योपाधिग्रहणं सर्वेश्वरः और मायोपाधिक गुणोपाधिकत्वं भवति ब्रह्म विष्णु रुद्र इत्यादि एतेषां। वक्तारम् इति स्वनिष्पत्त्यादेव इति शेषः। भौविल्ये भवतां पार्श्वे पुस्तकं किं वर्तते? पीडीएफ ग्रन्थः न पुस्तकं नास्ति पुस्तकः ग्रन्थः वर्तते स्वामीजन परन्तु अस्य कोऽपि वर्तते तत् नवमः पृष्ठः ग्रन्थस्य उद्घाट्यते। मायिनम् इति तत्पारवश्याद् अज्ञत्वेन वक्तृत्वासामर्थ्यम् आशङ्क्य निराचष्टे विभक्स्मिति। समाविदन् इति प्रातिभं ज्ञानमुक्तम्। गप्तारम् इति स्वनिष्पत्त्यादेः इति शेषः। ये समाविदन् प्राप्तवन्तः तद्भवति प्रातिभं ज्ञानम्। एकस्तु भवति प्रत्यक्षं तो प्रातिभं ज्ञानम् अरूपत्वं तत्र इति अव्यक्तत्वे हेतुः। वक्तारम् वक्तृत्वम् एवं निर्विशेषस्य तथा कथं वक्तृत्वम् इति मायासम्बन्धात् कथञ्चित् संविशेषत्वं प्राप्यरीत्याह। तत्र निरवयवत्वात् कण्ठ तालु ओष्ठ उरः इत्यादि स्थानानाम् अभावात् तो एतेषां वक्तृत्वं तत्र कथं स्यात्? तो इति वक्तृत्वम् इति पदं भवति मायासंसर्गेण। वक्तारमजमप्यक्तम् अरूपं मायिनं विभ्रम। वक्तारं मायिनम् अजम् अव्यक्तम् अजत्वे अव्यक्तत्वे वक्तृत्वं नास्ति। तो वक्तृत्वं कथं स्यात्? मायिनः माया सम्बन्धात्। गुणमात्र गुणसाम्यमात्रा मात्रं माया भवति। माया अत्र प्रकृतिः पर्यायः गुणसाम्यमात्रं भवति। तस्मिन् क्षोभम् उत्पाद्य मायायां क्षोभम् उत्पाद्य त्रिगुणात्मिका माया ततः प्रकृत्या मायायां प्रधाने क्षोभम् उत्पाद्य त्रिगुणात्मिका माया भवति। सविशेषत्वम् इति वचन शक्ति योग्यता कारत्वम् इति भावः। विद्या सुत्यादि प्रयोजन पूर्वम् अस्य प्रसङ्गः जातः। शब्दोक्तम् अपरमधिकारी विशेषणं गुरुविशेषणम् अप्याह विचारक्षमा। तो अधिकारिणः गुरूपसदनादियुक्ताश्चाधिकारिणः स्वलक्षणसम्पन्नाः यदि तत्र विद्या विनयादि संपन्ना गर्भदानादि संस्काराः गुणविशिष्ट उत्पत्तिमान् यद् गुणविशिष्टेषु उत्पन्नः यदि अधिकारी एवं सति यदि गुरूपसदनं नास्ति तो तस्य तत्सर्वम् आभासमात्र। गुरूपसदनानन्तरम् एव तस्य अधिकारपरिपाकः भवति। यद्वा गुरुणा अनुगृहीतस्य एव तत्र उत्तमत्वम्।
गुरुविशेषणम् आह विचारक्षमा। मेधावी पुरुषो विद्वान् ऊहापोह विचक्षणः तद्भवति विचारक्षमः गुरुः। तो गुरुश्च विचारक्षमा गुरुपसदनयुक्ताश्चर्यकारिणः विचारक्षमा तत्र भवन्ति। विचारक्षमा नाम ये ऊहापोह विचक्षण विचारे समर्थाः। गुरुविशेषणम् अप्याह विचारक्षमा इत्यादिना अत्र एतस्मिन् प्रकरणे किञ्च एवम् उत्पन्नानां स्वनिष्पत्त्यादिविचारिणाम् अधिकारिणां स्वाधिकारं महिम्ना एव तादृग्गुरुसम्भवः तत्प्रतिपत्तियोगश्चेह सूचितः मायिनोऽपि इति न केवलं ब्रह्मादीनाम् एव। तत्र केवलं ब्रह्मादीनाम् एव तत्र ब्रह्मादीनामेव तत्र गुरुत्वम् अधिकारित्वं नास्ति, किन्तु मायिनोऽपि इति मायावतः माया संसर्गं विना वक्तृत्व वचन शक्ति योग्याकारत्वाभावात् मायिनोऽपि अधिकारी यद्वा मायित्वमात्रेण इव नवचन उत्पपत्ति इति भावः। मायित्वमात्रेणैव नवचनोपपत्तिः। तत्र मायित्वं कश्चित् माया नाम माया त्रिगुणात्मिका माया इत्येव अत्र अभिप्रेता। नवचनोपपत्तिः मायिकत्व केषाञ्चित् मते मायित्वमात्रेणैव वचन वक्तृत्वं न भवति, अवक्तृत्वम् इति छेदः। तो तत्र पदच्छेदे कृते सति मायित्ववक्तृत्वम् अर्थात् वक्तारम् अजमव्यक्तरूपं वायिनं विपुम्। तत्र पदच्छेदः भिन्नतया क्रियते। तत्र वक्तारमजमव्यक्तम् अच्छा अवक्तृत्वं वक्तारम् अजम् वक्तृत्वं वक्तारम् अच्छा इसे टीकायां वक्तारमजमव्यक्तम् टीकायां वक्तारं वक्तृत्वा सामर्थ्यम् आशंक्य निराचष्टे वक्तृत्व असामर्थ्यम् अवक्तृत्व सामर्थ्यम् कथं वक्तृत्वम् इति माया संबन्धात् कथम अवक्तृत्वम् इति माया संबन्धात् विचारक्षमा रूपसनादिकाश्चाधिकारिणः गुरुश्च निग्रहानुग्रह शक्तिमान् इत्येतत् सूचितम्। अवक्तृत्वम् इति पदच्छेदः तत्सर्वं विधि स्थानविशेष इह दुग्धारणवः। तत् दुग्धारणवः क्षीरसागर एव अत्र स्थानविशेषः यत्र त्रिदेवाः प्राप्नुवन्ति। मूर्तिविशेषो नीलोदपल प्रख्यमित्यादि लक्षणः। मूर्त्याभासेन दुःखाप्तौ झषसङ्गसमाकुले मरुदसङ्घट्टनोत्कीर्णा लहरीकणशीतले झषसङ्घसमाकुले मरुदसङ्घट्टोत्कीर्णलहरीकणशीतले दुग्धावधौ मूर्त्याभासेन मायिनोऽपि स्थानमूर्तिविशेषादिसम्बन्धाभावे अवक्तृत्वम् आशंक्य क्रमेण तत्सर्वं संपादयति मूर्ति इत्यादि। मूर्तिर्माया शक्तिबीजम् आसमन्ताद् भासते इति आभासः प्रणवः। मूर्त्याभासः प्रणवः ओंकार। ओंकाराद् परश्चापरस्मृतः प्रणवे नित्युक्तस्य न भयं विद्यते क्वचित्। प्रणवादि प्रकारः भवति मूर्धः अमूर्तः। तो अमूर्ते मूर्तस्य मूर्त्याभास एव। मूर्त्याभासः अत्र प्रणव एव। दुग्धारणवादीनां सबुद्धाव अवभासि तत्शैतविग्रहस्य तथा अनवभासात् आभासग्रहणम्। मूर्त्याभासः किं स्वबुद्धावाभासेऽपि क्वचित् दुग्धारणवः यथा दुग्धपूर्णपात्रम् अवलोक्य तादृशम् एव दुग्धेन परिपूर्णं क्षीरसागरः समुद्रार्णवः वर्तते इति बुद्धौ तस्य आभासः भवति, बुद्धौ अवभासः भवति। किन्तु तत् शैतविग्रहस्य तथा अनवभासात् आभासग्रहणम्। क्षीरसागरे तत्र अवलोक्यतां ये किं वर्तते ध्यानश्लोकः शान्ताकारं
पद्मनाभं सुरेशं विश्वात् विश्वाधारम गगनसदृशं तत्र विश्वाधारम यह विश्वस्य आधार आधारा आधेयत्व भाव यत्र वर्तते विश्वैकस्मिन् देशे स्थितेन विश्वाधारः तत्र कथम् अधिगन्तुं शक्यते तस्य यथार्थतः यथा प्रत्यक्षादि अनुमानादिविधौ तस्य तत् शैदविग्रहस्य आभासः शैदविग्रहस्य प्रतीतिः यद्वा अनवभासः अनवभासात् आभासग्रहणम् तत्र विश्वे गीतायाम् एकादशमेऽध्याये एवं प्रोक्तं भगवता नाहं दृष्टः अनेनैव चक्षुषा तव चक्षुषा मम रूपं विष्णुरूपं द्रष्टुं न शक्यते यतो हि इदानीं त्वं विश्वस्यैव अन्तर्वर्ति विश्वस्य एकस्मिन् देशे स्थितः तो तेन विश्वं द्रष्टुं न शक्यते दिव्यं ददामि अहं विश्वोत्तीर्णः स्वचक्षुंसि दास्यामि तेन तव विश्वरूपदर्शनं भविष्यति एवमेव यः यद्यपि दुग्धारणवादीनां तु स्वबुद्ध्या अनुमानादि यथा कटोलिकायां दुग्धपूर्णपात्रे यथा दुग्धं भवति तदैव अनन्तानन्द यथा लोके समुद्रात् ये अर्णवः वारे वारी समुद्रजलेन परिपूर्णं समुद्रं वर्तते तथैव जलस्थाने दुग्धम् आरोप्य एवमेव कश्चित् दुग्धसंष्कीरार्णवः भविष्यति इति अनुमीयते तस्मिन् यः शेते दुग्धार्णवा अनन्तभोगयो तत्र शैदविग्रहस्य एवम् आभासः न शक्यते अतएव एवं प्रतीतिः न शक्यते अतएव आभासग्रहणम् तत्र केवलं मूर्त्याभासः इति मूर्त्याभासेन दुग्धाब्दौ झषशङ्खसमाकुलैः मूर्त्याभासेन दुग्धारणवे झषशङ्खसमाकुले मूर्त्या अग्रे पठितुं शक्यते अपि ठीक समझना यद्वा अर्थान्तरोहे दुग्धार्णवानन्दभोगयोः स्वेच्छामात्रविभावितयोः अधुना दर्शनं जातं न तद्वद् मूर्तेः तद् दुग्धार्णव अनन्तभोगयो तत्र अनन्तस्यापि दर्शनं तत्र ऊह्यते यदा यावत् चक्षुषां गतिः तावत् चक्षुषा अवलोक्यते तदनन्तरं यावत् मनसः गतिः तावत् मनसा अवलोक्यते तदनन्तरं यावत् शास्त्रादिमुखेन यज्ञातं मनसा किन्तु ऊहितं न शक्यते तावत् बुद्धेर्गतिः ततोपि अग्रे यदि यत्र भवति तद्धावतानन्यो नत्येति तिष्ठत् तस्मिन्नपो मातरिष्वा ददाति इति उक्त्या तदनन्तरम् इन्द्रियादीनाम् अविषयत्वं यत् भवति तत् केवलं तस्य प्रातिभं ज्ञानमुपरि भवति यद्वा शास्त्रप्रत्यक्षं भवति तद्धावतो अन्या नत्येति तिष्ठति यत्र क्वापि मनः याति यत्र क्वापि बुद्धिः याति तत्पूर्वमेव तत्र पूर्वमेव प्रतिष्ठितम् आत्मा तत्र पूर्वमेव प्रतिष्ठितं भवति अत एव तत् तावत्विद् अनन्तभोगस्य अपि किं मनसा किं भवति बुद्धौ अवभासः शक्यते किन्तु तस्मिन् यः शेते दर्शनं तत्र यः शेते अनन्तभोग स्वेच्छामात्रविवादयोर् अधुना दर्शनं जातं न तद्वन्मूर्तेः तद्वद् भगवतः शेषशायिनः किं फणासहस्ररचिते नागपर्यङ्कभूषिते किं वर्तते यः शेते योगमास्थाय तस्मै निद्रात्मने नमः तत्र भगवतः विष्णोः तद्वत् चाक्षुष और किं मानसप्रत्यक्षं वा बुद्धिप्रत्यक्षं वा शास्त्रप्रत्यक्षं वा न भवति एवमेव अतएव पश्चात् स्वमूर्तिं व्यदर्शयित्यपि अभिधानं स्वयं स्वात्मानं यमैव एष बिभ्रनुते तनुं स्वां तेनैव किं लभ्यते एष आत्मा अतएव पश्चात् स्वमूर्तिं स व्यदर्शयिति इति अभिधानं तो तत्र स्वचक्षुषा स्वारेण मनसा कल्पितेन बुद्ध्या ऊहितेन तत्र भगवतः मूर्तेः आभासमात्रं भवति आभासग्रहणं भवति साक्षात् तस्य ग्रहणं न भवति श्वेतद्वीपादिपलक्षणार्थम् आदिग्रहणं तो तद्वत् मूर्तेन न भवति मूर्तिदर्शनं कदानीं भविष्यति इदानीं भगवान् स्वयं स्वात्मानं ग्राहयिष्यति अत एव पश्चात् स्वमूर्तिं च व्यदर्शयत् स्वमूर्तिं व्यदर्शयत्
सर्वेश्वर प्रणवोपाधिकम् इत्यर्थः तत्र सर्वेश्वर प्रणवः भगवती भवती हृल्लेखा और प्रणवम संयोज्य भवती हृल्लेखा प्रणव तत्र ये सर्वं गुरुमुखादेव अवगन्तव्यं ते समावेदन् इति त्रिमूर्तयोगस्य मुनयः सूच्यते कस्य सर्वेश्वर प्रणवस्य निर्विशेषा चिन्मात्रस्य मूर्तिपक्षत्वात् तस्या इति भावः आसमन्तात् भासत इति यदुक्तम् ओमित्यन्तरनदति नियतं यः प्रतिप्राणिशब्द यत्र शब्द किं साम्बपञ्चाशिकायाः श्लोकः वर्तते ओमित्यन्तरनदति नियतं यः प्रतिप्राणिशब्दः वाणी यस्मात् प्रसरति परा शब्दधनमात्रगर्भा प्राणापानौ वहति च समौ यो विधो गाससक्तो धियस्तं तं सपदि परमादित्यमाद्यं प्रपद्ये पानश्वेत सानश्वेत श्वेता भवतु नित्यमूर्ति प्रसन्न। अच्छा ये वर्तते जी स्वामी चरण भवता एक बारं अच्छा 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 मैं लेखन्दर नदति नियतं यः प्रति वाणी यस्मात् प्रसरति परा शब्दतन्मा अग्रे प्राणापानो गसति निरतैः यद्वा जी प्राणापानो इदमेव पानग्रसनिरतैः प्राप्यते ब्रह्मनाडी सानश्वेता भवति परमा नित्यमूर्ति प्रसन्न। ओमित्यन्तरनदति नियतं यः प्रति प्राणिशब्द विग्रहभूतेन शब्दाविभक्तत्वादर्थस्य इति भावः विग्रहभूतः किं मूर्तिमाया शब्द अविभक्तत्वाद् अर्थस्य तत् ईश्वरदशायां भवति पश्यन्ती वाची शब्दार्थयोः अविनाभावः भवति गायकत्राणकथनात् गायकत्राणकथन गायन्तुं त्रायते इति गायत्र्या एका व्युत्पत्तिः एवम् अपि वर्तते ब्रह्मादयः सूक्तिभिः स्तुतिभिः स्तोत्रत्वाद् गायकाः तेषां त्राणं तदीयसर्गाधिकृत्य उपदेशः तत्क्रमीहित समीहित साहाय्यकाचरणं देवतां च इति विश्वस्य सर्वेश्वराभिधानात् इति भावः अस्य सर्वेश्वर मंत्रस्य ओम बीजं ह्रीं शक्तिः मोक्षिमन्त्रः इति मूर्तिः शक्तिबीजमेव इह वैष्णव एव पीठन्यासः प्रणवस्यपि वैष्णवपीठ एव न्यासः भवति सामान्यपटलोक्तन्यासः सर्वत्र कार्या सावरणैः त्रिभिर्मूर्तिभिः इन्द्रादिभिश्च पूजा तो सावरणैः अकार उकार मकार यद्वात्र केषाञ्चित् विने लकार लकारम् आरभ्य लकार वकार रकार यकार हकार इति पञ्चतत्त्वानां मण्डलानि निर्माय तस्तेषां भवति तेषाम् अग्रे भवति देवतानां तत्र इन्द्रादिदेवतानाम् इन्द्रादीनाम् आयुधानां च पूजनं भवति तस्य च तदा यथाश्रुतः तावदर्थः स च स्पष्ट एव इत्यर्थः तत्र लहर्यस्तरङ्गाः आगमैः किम् आमर्ष संस्पर्शः क्षीरसागरपर्णने अस्य लहर्यः सर्वेषां निदानं वर्तते लहर्यः किम् अनन्तभोगविमले अनायुधविराजिते शयितं शाङ्गिणं शर्व शौरिपदमुपस्तदा तो तदानाम यदानीं भगवान स्वात्मानं दर्शयति आविर्भवति आविरमयेधिवेदस्य म आङ्गिष्ठः मूर्याभासेन दुग्धावधौ जडसङ्गसमाकुले मरुदसङ्घट्टनो किरण लहरी कणशीतले तो तत्र मूर्तिसम्बन्धित्वेन भासति मूर्त्याभासाः ह्रासादिका घ्रामादिकाः सप्रणवा अङ्गानि इति अंगसूचना प्रकारः इति स्पष्टं बहुवारम् अस्मिन् शास्त्रे प्रवृत्तं रां ह्रीं रूं ह्रैं रौं ह्रः इत्यादिभिः हृदयादिन्यासः अङ्गुल्यादिन्यासः क्रियते मूर्तावभास इति विग्रहोऽपि दर्शितः चैतन्याभास इति अत्र मूर्ताव अवभासः चैतन्याभास इत्यनेन पदेन लक्ष्यते अतः तद्दिवा भास समानाभास
समानमाभास अतः तद्दिवाभास मानमाभास तत् तद् दिवाभासमानम् आभासः इति चिन्मात्रं मायाशक्तिः तत्र चिन्मात्रं सर्वदा चैतन्यरूपत्वात् चिदिः स्वतन्त्रा विश्वसिद्धिः हेतुः इति उक्त्या चितिः चिन्मात्ररूपा भवति मायाशक्तिः तस्यां सत्त्वलक्षणस्वच्छांशः तत्र चिदाभासः तस्मिंश्च प्रतिबिम्बं तदतिरिक्तं चिन्मात्रलक्षणम् एव च बिम्बम् इति षट्को अर्थः सम्भवति चिन्मात्रलक्षणं बिम्बम् इति अस्मिन् चिन्मात्रमायाशक्ति मूर्तावभास इत्यादीनां षड्विधः अर्थः सम्भवति अनेन ये विवरणकारम् उद्यदादित्यकिरण प्रशांति शिशिरोदये पूर्णचंद्रकरामर्श प्रतिक्षुब्ध जलाशये अनंत भोग तत्र प्रतिक्षुब्ध पूर्णचंद्र कला पूर्णचंद्रस्य ये अत्र द्वितीयः वर्तते ब्रह्मादिषु प्रतिबिंबं प्राधान्यतो गह्यते अभिमतार्थ प्रश्रय योग्यतोपपत्तेः एवं च अजमव्यक्तरूपं विधि साहं मया एव इति च एतत् सर्वम् उत्पन्नं भवति एतत् सर्वं अभ्यन्तरे अर्थात् यदा ब्रह्मादिभ्यः तत्र बहिरात् बहिष्ठः कश्चित् क्षीरसागरः तत्र नास्ति शुद्धमन्तःकरणमेव क्षीरसागरः क्षीर इति अग्रे वक्ष्यति किञ्चैव परब्रह्मसाक्षी सर्वेश्वरादि गुरुक्रमो अपि यः सूचितो भवति आभासिनः शयन इति यस्य चैतन्यस्य अयमाभासः स आभासो साक्षिरूप साक्षी चिद्रूप सर्वेश्वरः कृष्णे भी माया तत्कार्ये तदिष्ठानदया तत्साक्षिदया च व्याप्तस्य साधकबुद्धौ तद्दर्शन योग्यतया अभिव्यक्तिरेव शयनम् अत्र शयनम् इति पदेन किम् अभिप्रेतम् आभासिनः शयनं परब्रह्म साक्षी सर्वेश्वरादि गुरुक्रमो अपि यः सूचितो भवति आभासिनः शयनः यत्र मूर्त्याभासः तस्य शयनं तो ब्रह्मणि अर्थात चैतन्यस्य अयमाभासः स आभासी साक्षात् चिद्रूपः सर्वेश्वरः कृत्स्ने माया तत्कार्ये तदधिष्ठानतया तत्साक्षितया च व्याप्तस्य अत्र व्याप्यव्यापकभावः यदि अधिष्ठानत्वं तर्हि व्याप्यव्यापकभावः अपि भवति तत्र द्वितीयसचिवपरम्परातः पंचमहाभूतेषु अन्तर्यामितया व्याप्नोति स्वयं तु नास्ति तो तत्साक्षितया च चकारेण व्याप्तस्य साधकबुद्धौ तद्दर्शन योग्यता अभिव्यक्तिरेव शयनम् तो पुरुषु शेते अर्थात शयनं करोति इति पुरुषः इत्यस्यापि व्युत्पत्तिः अत्र सुसङ्गतम् माया तत्कार्ये तदधिष्ठानतया तत्साक्षितया च व्यापकस्य साधकबुद्धौ तद्दर्शनयोग्यतया अभिव्यक्तिरेव शयनम् द्वारत्वम् इति आभासे प्रतिबिंब संभवात् प्रतिबिंबस्य च बिंबतो अनन्यत्वात् इति भावः तो आभासे प्रतिबिंबत्व संभवात् आभासः नाम प्रतिबिंबत्व तो प्रतिबिंबस्य च बिंबो अनन्यत्वात् यथा कशोलिकादौ निक्षिप्तस्य चन्द्रमसः प्रतिबिंबं चन्द्रमसा भिन्नं न भवति एवमेव आभासः अपि साक्षिचिद्रूपस्य बुद्धौ यत् साक्षिचिद्रूपस्य अवभासः भवति नहीं अत्र आभासे प्रतिबिंब संभवात् आभासे आभासः प्रतिबिंबः आभासे प्रतिबिंबत्वं प्रतिबिंबस्य च बिंबतो अनन्यत्वात् बुद्ध्यादौ तत्र बुद्धिस्थानीये कचोल घटशराबादौ निक्षिप्तं सूर्यस्थान आत्मस्थानीय अर्थात चैतन्य जीवस्थानीयस्य सूर्यादीनां प्रतिबिंबः भवति स च प्रतिबिंबः बिंबात् पृथक् न भवति एवमेव बिंबतो अनन्यत्वम् अत्र शंका क्रियते ननु बुद्धौ साक्षिरूपावभासे किमाभासेन बुद्धौ ये साक्षिचिद्रूपावभासः बुद्धौ भवति साक्षिचिद्रूपावभासे तत्र आभासेन किम् आभासे इति किमर्थम् अत्र परिकल्प्यते तो यदुक्तं ब्रह्मविद्याधिरूढा सती इति उच्यते सर्वेश्वरावभासो हि यः वाच्यो न साक्षी चिन्मात्रावभासः अत्र आभास इति पदेन सर्वेश्वरस्य सर्वेश्वरः भवति अत्र अपवादशेषी अपवादः शरीरापवादः गुणापवादः और तृतीयः किम् आसीत्
एतेषां शेषी भवति सर्वेश्वरः तस्य आभासः अत्र वाच्यः साक्षी चिन्मात्रावभासः अत्र नाभिप्रेतं तस्य आभासादि आभासादि अनुपपत्ते चिन्मात्रस्य अवभासः अत्र न भवति यद्वा ब्रह्मादीनां ये स्पष्टं भवति न वा जो साक्षी एकः भवति सामान्यचैतन्यं द्वितीयं भवति विशिष्टचैतन्यं बुद्ध्या यत् अवभासते बुद्धौ यदवभास्यते तत् भवति सामान्यचैतन्यं बुद्ध्या यदवभास्यते तद्भवति विशिष्टचैतन्यं बुद्धिः यथा अवभासति बुद्धि अवभास्यं यथा अवभासते तद्भवति सामान्यचैतन्यं तो तत्र सर्वेश्वरस्य आभासः भवति आभास इति पदेन आभासपदेन सर्वेश्वरस्य अवभासः अभिप्रेतम् और साक्षी चिन्मात्रस्य अवभासः अत्र अवभासपदेन नाभिप्रीयते यद्वा ब्रह्मादीनाम् आभासाः व्यष्टयः सर्वेश्वराभासाः तेषां समष्टिः व्यष्ट्याभासः ब्रह्मादीनाम् आभासः सर्वेश्वरस्य अर्थात् ब्रह्मादिभ्यातीतस्य आभासः तेषां समष्टिः गुणसाम्योपाधित्वात् सर्वेश्वरेण स्व व्यष्ट्याभासमानानां समष्ट्याभासाकारेण अवभासनं यः अभिप्रेतं सकलमन्त्रन्यासजपयोगानामपि इयमेव स्थितिः गुणसाम्योपाधित्वात् सर्वेश्वरेण स्वव्यष्ट्याभासानां समष्ट्याभासाकारेण अवभासनम् अत्र अभिप्रेतं तत्र समष्ट्याकाशः व्यष्ट्यावभासः घटशराबादौ सूर्यस्य प्रतिबिम्बम् और समष्ट्याकाशः घटशराबादीनां प्रतिबिम्बानां बिम्बात् भेदाभावात् एकस्यैव तत्र आभासकत्वम् तत्र विवेकज्ञानफलं संसार मान्द्यम् इत्यादि अभिधानात् अभिधानात् च एतद्दवगमः कथं ज्ञायते तत्र विवेकज्ञानेन विवेकज्ञानं कथं भवति विवेकज्ञानं भवति संसारमान्द्यं संसारे यावत् संसारे औत्कट्यं भवति तेन यदबोधादिदं भाति यदबोधाद् विनिवर्तते संसारे तनु योगसूत्रं विवर्तते पातञ्जले ज्ञानमानन्त्यं ज्ञेय अल्पे ज्ञानमानन्त्यं यावत् ज्ञेयम् अल्पं तदानीं ज्ञानम् अनन्तं ज्ञेये ज्ञेयः यदानीम् अतिरिच्यते तदानीं ज्ञानं तेन परिच्छिन्नं स्वल्पं भवति इतः अग्रे श्वः विचारयिष्यामः किञ्चित् नित्याषोडशकारणो वा अवलोक्यते ओम मातश्रीपुरे परात्परतरे देवी त्रिलोकी महासौन्दर्यार्णवमन्थनोद्भवसुधा प्राचुर्यवर्णोज्ज्वलाम् उद्यतभानुसहस्रनूतन जपा पुष्पप्रभं देवभूः स्वान्ते मे सुरतु त्रिकोणनिलयं ज्योतिर्मयं माङ्गमयम् अच्छा तद्दिनम् एकैकस्य बीजस्य उपासनाफलम् उक्तं तदनन्तरम् आहत्य सम्पूर्णस्य फलं बहु वर्तते तस्य बहु महात्म्यम् अत्र प्रतिपादितं यदा तु परमेशानि परिपूर्णां प्रपूजयेत् प्रयच्छन्ति तदैवास्य खेचरी सिद्धिमुत्तमाम् इदानीं परिपूर्णां सम्पूर्णाम् आहत्य बीजत्रयादि बीजाष्टकं चतुष्षष्टि यतः कोट्यो योगिनीनां महोजसां चक्रमेतत् समाश्रित्य संस्थिता वीरवन्दिते अत्र भास्कररायस्य टीका महाचतुष्षष्टिकोटि योगिनीगण सेविता इत्यस्य व्याख्या अवलोकनीय आदौ संविधिनिपदे मध्ये बीजाष्टकं आदौ संबंधिनिपदे मध्ये बीजाष्टकं बहिः कलां ध्यात्वा अंगनारंगे जायते नंगवत् अंगनारंगे तत्र योषिदादीनां जगन्प्रदेशे तस्य ध्यानादिकं कृत्वा तत्र जनाः अनङ्गायते स्त्रीणां कृते अतीव सतु भवति किं स्त्रीणाम् अनङ्गायते यद्वा अनङ्गवत् जायते अनङ्गवत् प्रियः कामदेवः यथा अतीव रतिनयनलेह्येन वोषा ईदृशः स तु अतीव कमनीयविग्रहः जायते मध्यचक्रानुबन्धनं काञ्चनप्रयोगं प्रकाशयति मध्यचक्रबन्धनम् अर्थात् दशारत्वे
करशुद्ध्यादिविद्यानाम् एकैकं परमेश्वरी रुद्रयामलतन्त्रे तु कर्मप्रोक्तं मया पुरा। युद्रयामलतन्त्रे करशुद्ध्यादिविद्यानां वेदावता चक्रस्य चक्रस्थितानां देवतानां निरूपणं तेषां फलम् इत्यादिकं प्रतिपाद्य इदानीं करशुद्ध्यादिविद्या भवति। करशुद्धादिविद्या त्रैलोक्यमोहनचक्रस्य या योगिनी वर्तते प्रकटयोगिनी तस्याः एव मन्त्रं भवति, अर्थात् अमां सः। द्वितीयं भवति ये किं नाम सर्वरक्षाकरी विद्या। तत्र बालामुच्चार्य महात्रिपुरसुन्दरी स्वात्मानं रक्ष रक्ष स्वाहा इति भवति बालामन्त्रम्। रुद्रयामलतन्त्रे तु कर्मप्रोक्तं मया पुरा। मादनैर्मदनो भूत्वा पाषाणकुशधनुश्शरैः क्षोभयेत् स्वर्गभूताल पाताल तलयोषिता। एवम् अमां सवैं क्लीं स्वमास्मि स्वात्मानं रक्ष रक्ष स्वाहा इत्यादिकं कृत्वा सर्वासामेव योगिनीनां शोभकः भवति। तथैव शाक्तैर्देवेशी त्रिपुरीकृतविग्रहः साधयेत्येव गन्धर्व सिद्धविद्याधरानपि तत्र शाक्ता महावज्र प्रस्तारजनिताशरा नादनाश्चादिपरतः सर्वाकस्तन्नियोजिता। इतः अग्रे ये अस्य त्रैपुरीकृतविग्रहः रूपतया भावितशरीरः सर्वान् सर्वविधान् योषितजनान् वशीकर्तुम् अस्य सामर्थ्यं भवति। ये शाक्ताशरा मादनाशराः तत्र रुद्रयामले शाक्ताशरा इति सम्बन्धः। शाक्ताशरा यां रां लां वां सा भवति कामेश्वरबाणः, द्रां द्रीं क्लीं ब्लूं सा भवति शाक्तबाणः। तो शाक्ताशरा द्रां द्रीं क्लीं ब्लूं सः। अच्छा, अस्य माया स्त्रीपाश उच्यते। माया स्त्रीपाशः भवति आं ह्रीं, और माया ये भवति स्त्री आं भवति मायापाशः, ह्रीं भवति शक्तिपाशः। एवं अत्र अंकुशेति एवमेव ओहनीयम्। अंकुशस्तु सामान्यं। क्रों भवति कामेश्वरी अंकुशः, क्रों अपरः क्रों भवति माया तत्र परमेश्वर कामेश्वर अंकुशः। कामेश्वरी अंकुशः कामेश्वर अंकुशस्य एकसमानमेव। मुद्राया त्रिपुरायासु देवीसिद्ध्यष्टकान्विता ता एव सर्वचक्रेषु पूजाकाले प्रदर्शये। अदप्रधानविद्येयं त्रिपुरा परमेश्वरी नैतस्याः सदृशी काचित् विद्या देवीषु विद्यते। तत्र एकैकस्याः पृथक् पृथक् फलं भवति इति प्रतिपाद्य इदानीम् आहत्य सम्पूर्णायाः विद्यायाः फलं यद्भवति तस्य विद्यायाः फलं कोऽपि वक्तुं न शक्नोति। नैतस्याः सदृशी काचित् विद्या देवीषु, ईदृशी विद्या अन्या काचित् न विद्यते। विद्यानां तत्र प्रोक्तं न्यायतर्कव्याकरणशिल्पादिषु विद्यापदम् औपचारिकं भवति, किन्तु ब्रह्म सा विद्याया विमुक्तये मोक्षस्य हेतुभूताया विद्या सा एव विद्या इति पदेन निर्दिश्यते। पूर्वं मुद्राप्रदर्शनमात्रं प्रसक्तम्, इदानीं मुद्राप्रदर्शने गुणविधिम् आह मुद्रा क्षोभिण्याद्याः पूर्वोक्ताः यां त्रिपुरायाः सम्बन्धिन्याः मुद्रा सिद्ध्यष्टकान्विता, अर्थात् सर्वसंक्षोभिणी, सविद्राणी, सर्वाकर्षणी, सर्वशंकरी, सर्वरंजनी, सर्वनुवादिनी, सर्वांकुशा, सर्वखेचरी, सर्वबीजा, सर्वयोनि, सर्वत्रिखंडी, ये अणिमादि महाविभूति युक्ताः। तो प्रत्येकावरण देवतायाः अर्चनावसरे एक मूर्तिः सिद्धिः मुद्रा, सिद्धिः मुद्रा चक्रेश्वरी, एषां त्रिश्रेणां त्रयाणां पूजनं क्रियते। सर्वचक्रेषु पूजा काले प्रदर्शयेत् इति नान्यस्मिन् काल। अत्र जपमालां च मुद्रां च गुरोरपि न दर्शयेत्। अतीव गोपनीयत्वात् जपमुद्रा जपमाला गुरोः कृते अपि न उद्घाट्यते। न अन्यस्मिन् काल। अन्यत्र काले यत्र केवलं ये लोकरञ्जनाय यद्वा मयापि मुद्रा निर्माणं ज्ञायते इति ज्ञापनाय मुद्रादिप्रदर्शनं न कुर्यात् इति आगमशास्त्रस्य आज्ञा वर्तते। जपमुद्रां जपमालां च मुद्रां च गुरोरपि न दर्शयेत्, पूजाकाले प्रदर्शयेत्, अन्यसमये नहि इति ऋषिविमर्शनीकारः। मुद्राया त्रिपुरायास्तु इत्यारभ्य पूजाकाले प्रपूजयेदित्यन्त्यस्य अत्र प्रदर्शयेत् प्रपूजयेत् इति प्रपूजयेदित्यन्तस्य अयमर्थः। हे देवी त्रिपुरायाः मुद्रा अत्रैव प्रदर्शिताः, ताः सृष्ट्यस्य संहारात्मकचक्रत्रितयेऽपि पूजाकाले यथानुक्रमेण सिद्ध्यष्टकानन्तरं
प्रपूजनीया इत्यर्थः। वासां पूजनमपि क्रियते, प्रदर्शनमपि क्रियते। यत् प्रदर्शनं क्रियते तत्र पूजनं, तत्र प्रति आवरणदेवतायाः मुद्रा और तदनन्तरं स आहत्य योनिमुद्रायाः प्रदर्शनं क्रियते और आवरणदेवतायाः चक्रेश्वरी, सिद्धिः और मुद्रा तेषां पृथक् अर्चनमपि प्रपूजनीया, अत एव प्रपूजनीया इति पदम् अत्र अर्थरत्नावलीकारेण स्वीकृतम्। सिद्धयो मणिमादयः, अष्टकाः ब्रह्माण्यादयः, अथ प्रधानविद्येयं त्रिपुरा परमेश्वरी इति इयं महात्रिपुरसुन्दरी विद्या आत्मविद्यानां प्रत्यङ्गद्वय ज्ञप्तिकर्तृस्वभावलक्षणस्य परमशिवस्य इच्छातमत्वात् प्राधान्येन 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 स्वरूपभूता इत्यर्थः। सन्तु अन्यापि विद्या स्वरूपभूता शिवस्य, किन्तु इयं तासां मप्याधारभूता। अवलोक्यतां सर्वव्यापको हि यथा सर्वव्यापकः सर्वशरीरव्यापकः पुरुषः दक्षिणे यक्षिणी सर्वाधिकम् उपलभ्यते, एवमेव परमेश्वरस्य शरीरभूता अन्या विद्या। कथम्? आद्या भवति कर्णद्वयं, त्वग् धातुर्भवति, त्वचा भवति मातङ्गी विद्या, नेत्रद्वयं भवति त्रिपुराम्बिका, जिह्वाग्रे भवति लक्ष्मी, नासाग्रे भवति बगलामुखी, वाचि भवति दाराम्बा, हस्तयोर्भवति छिन्नमस्ता, पादयोः भवति त्रिपुरभैरवी, वायुस्थाने भवति धूम्रावती और मेढ्रे भवति भुवनेश्वरी। एवं दशमुद्राः परमेश्वरस्य शरीरसम्बन्धिन्याः। तो आसु सर्वाधिकं चैतन्यं को प्राप्यते? चक्षुंषि, चक्षुषि चैतन्यं भवति। अत एव महत्त्वपरा भट्टारिका चक्षुषि भवति। यद्यपि सर्वापि विद्याः अस्य मया एव एवम् अर्थः उहितम्, सर्वापि विद्याः समानतया सन्तु अन्यापि अपि विद्याः स्वरूपभूताः शिवस्य, किन्तु इयं तासाम् अपि आधारभूता। तत्र चक्षुषां सर्वोत्तमत्वात् अतो अस्याः प्राधान्यम् उच्यते इत्यर्थः। नैतस्याः सदृशी काचिद् विद्या देवेषु विद्यते यत इयं समस्तमन्त्राणां विद्यानां च प्रसवभूः। सर्वापि विद्या अस्मात् एव निर्गता। परमशिवात्मचित्शक्तिरूपा, परमशिवात्मचित्शक्ति परमशिवेन अविनाभावभूता नित्यसामरस्यापन्ना इव अनया एव विद्यया सर्वापि निर्गता। केषाञ्चित् मते कस्मिंश्चित् रहस्यशास्त्रे एवं लिखितं, यथा चतुराम्नाय प्रवेशः भवति, पूर्वाम्नाय, पश्चिमाम्नाय, उत्तराम्नाय, दक्षिणाम्नाय, तदनन्तरं रत्नप्रदीपवलयः भवति, तदनन्तरं मणिमयमहासिंहासनं भवति। मणिमयमहासिंहासनस्य उपरि तत्र ब्रह्मैकमञ्चपाद, विष्णुमैकमञ्चपाद, रुद्रमैकमञ्चपादः, ईश्वरमैकमञ्चपाद, सदाशिवमैकमञ्चफलकः। तो अधस्तात् मञ्चफलकपर्यन्तम् आरोढुं सोपानसरणिर्वर्तते। तत्र 10 सोपानानां सरणिः वर्तते। तो तान् आरुह्य भगवती सदाशिवमय मञ्चफलकं विराजते, मञ्चफलकम् आरोहति। तासु तेषु सोपानेषु 10 महाविद्याः सन्ति। तो सर्वापि विद्याः स्वरूपभूता, किन्तु इयम् आधारभूता। यत इयं समस्तमन्त्राणां विद्यानां च प्रसवभूः, मन्त्राणामपि प्रसवभूः। मन्त्राणां जननी तोत्र भवने वाग्वातिनीत्युच्यते इति उच्यसे। प्रसवभूः परमशिवात्मकचित्शक्तिरूपा। अत एव कारणाद् एतस्याः महात्रिपुरसुन्दर्याः विद्यायाः सदृशी अन्या काचित् विद्या न विद्यते इति यावत्। प्रसवपरतन्त्रे पशुपतिः पुनस्त्वन्निर्बन्धात् किं वर्तते? निखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमिवापि इदरदितम्। भगवतः सर्वादौ चतुष्षष्ट्या तन्त्रे प्रसवपरतन्त्रे पशु, तत्र चतुष्षष्ट्या तन्त्रैः तत्तत् कामनाविशेषम् उद्दिश्य विद्यानां प्रतिपादनं भवति। तत्र मारणा, तद् षड्कर्मसु यद्वा केवलं वाक्शक्त्यर्थं, यद्वा कवित्रत्व नित्यस्य प्राप्त्यर्थं,
सर्वासामेव विद्यानाम् इतरासां विद्यानां तत्तत् तन्त्राणां तत्तत् केवलं फलप्रयोजनं भवति, केवलं कश्चित् प्रयोजनविशेषम् उद्दिश्य एतेषां प्रवृत्तिर्भवति। यथा प्रसवपरतन्त्रैः पशुपतिः पुनस्तन्निर्बन्धादखिल पुरुषार्थैकघटः। निर्बन्धः भगवत्या प्रार्थितः। यद्वा भगवत्याः श्लेषात्, भगवत्याः सम्पर्कात्, भगवत्या सम्पृक्तः भगवान् विमर्शशक्त्याः सम्पृक्तः प्रत्यवमर्शात्मिका स्वात्मा भेदेन अभ्युपगमिका भगवती ब्रह्मविद्यां प्रवर्तयति। सा अतएव अस्य अन्यतमत्वम् अत्र प्रतिपाद्यते अर्धरत्नावलीकारेण। प्रतिपादितक्रमेण एवं विशिष्टेयं त्रिपुरा विद्या इति यतः अत इति प्रधानविद्या सर्वासां विद्यानां तस्यैव प्राधान्यं सर्वत्र स्वीकृतम्। इयं या मया अत्र प्राधान्यं नाम अत्र न्यूनातिरेकित्वप्रसङ्गात् नास्ति। एका सती भगवती परमार्थतोऽपि सन्दृश्यसे बहुविधा नर्तकी। एका एव सती यथा काचित् शैलूषी नटी वा नानावेशधारिणी नानावेशान् धृत्वा नाट्यं करोति, किन्तु तस्याः सा अपरा न भवति, सा तु एका एव भवति। एवमेव एका एव विद्या नानारूपधरा, अर्थात् आद्या मातङ्गिनी, त्रिपुरा, लक्ष्मी, बगला, तारा, छिन्नमस्ता, त्रिपुरा भैरवी, धूमावती और किं नाम भुवनेश्वरी इति नाना रूपान् धारयन् सा एका एव भवति। तस्यां कश्चित् सद्वितीयत्वं न आयाति। प्रातिपदिकं प्रतिपादितक्रमेण एवं विशिष्टेयं त्रिपुरा विद्या यतः अत इति प्रधानविद्या सर्वासां विद्यानां मध्ये। इयं या मया तव हृदयङ्गमतां नीता त्रिपुरापरा भट्टारिका परमेश्वरी इति आमन्त्रणम् एतस्याः सर्वविद्या प्रसवभूमेरित्यर्थः। सर्वासाम् अपि विद्यानां प्रसवभूमि विद्या वर्तते। एवमेव मध्यप्रपूजनात् देवी वाक्पतिर्जायते परः। अत्र मध्यप्रपूजनं वाक् ईंकारस्य ककार लकार वर्ज्य कामकलायाः ध्यानेन अपि वाक्पतिः अर्थात् सारस्वतं प्राप्यते। कथं प्राप्यते? तत्र यन्नित्ये तव कामराजमपरं मंत्राक्षरं निष्कलं तत्सारस्वतमित्यवैति विरलः कश्चित् बुधश्चेत् भुवि आख्यानं प्रतिपर्व सत्यवचन यत्कीर्तयन्त्यो दिजा प्रारंभे प्रणवास्पदं प्रणयिता नीतोच्चरन्ति स्म। यथा प्रणवः सर्ववेदे सर्वत्यनोंकृतं पूर्वं पुरस्ताच्च विशीर्यते। यदि वेदादौ प्रणवः न जप्यते सर्वान्ते च प्रणवः पुनः न जप्यते तत्सर्वं विशीर्यते, छिन्नाभ्रमिव नश्यति। तद्वद् इहापि शाक्तेषु मंत्रे तत्र अतीव गुह्य गोपनीय प्रसंगे कामकलायाः सारस्वतं प्रयोगं भवति। तत् केचित्सु एव शाकीयेषु एवं वर्तते। यहाँ पे प्रणवास्पदं प्रणयिता नीतोच्चरन्ति स्म। कस्मिंश्चित् शाखाविशेषे प्रणव इति स्थाने ईंकार एव उच्चार्यते। प्रारंभे प्रणवास्पदं प्रणयिता नीत्वा उच्चरन्ति स्फुटम्। यह एवं जानाति कश्चित् विरलः भुवि यदि कश्चित् स्यात् कश्चित् विरलः द्वित्रा सन्ति न पंचशः इति न्यायेन अत्र कामकलायाः ध्यानेन महत्वा वाचस्पत्यम् अर्थात् तस्य महत्सारस्वतं जन्यते। पूजायां चक्रं मध्यपूजा मध्यप्रपूजनात् च महाचक्रं मध्यत्र्यस्यार्चनात्। महाचक्रस्य श्रीचक्रस्य निर्णयित्रा एकस्य पूजाफलं पृथक् पृथक् स्पष्टमेव निर्दिष्टम्। तत्र सर्वादौ समष्टिचक्रस्य पूजनं भवति। बिन्दुम् आरभ्य भूभुर्पर्यन्तं भवति सृष्टिक्रमेण पूजनं। बिन्दुम् आरभ्य चतुर्दशार्पर्यन्तं पुनः दश तत्र किं नाम भूभुर
भूपुर खोरशार खोरशदल अष्टदल तदनन्तरं पुनः चतुर्दशार दशारद्वय एतेषां पूजनेन भवति स्थितिक्रमः। तदनन्तरं भवति भूपुरम् आरभ्य बिन्दुपर्यन्तं पूजने संहारक्रमः। तो येन यं कमपि क्रमम् आसाद्य मध्यप्रपूजनात् श्रीपूजाचक्रस्य तत्त्वनिर्णयी निर्णयित्र एकस्य पूजाफलं पृथक् पृथक् स्पष्टं तत्तत् यथा अन्तर्दशारे भवति मन्त्रमहेश्वराः तत्र पूजनेन मन्त्राः सिद्ध्यन्ते। मन्त्राणां सिद्धिर्भवति। नामतः विसर्वरक्षाकरयन्त्रं तत्र शरीरस्य रक्षा भवति। तत्र पूर्वं सकलाः विज्ञानकला प्रलयकलाः सकलाः मन्त्राः अत्र भवन्ति। मन्त्रमहेश्वराः एवं प्रत्येकचक्रस्य पूजनस्य पृथक् पृथक् फलं भवति। आहत्य सम्पूर्णस्य श्रीपूजाचक्रस्य तत्त्वनिर्णयित्री एकस्य पूजाफलं पृथक् पृथक् स्पष्टमेव निर्दिष्टम् इति अर्थरत्नावलीकारस्य चतुर्थः पटलः। तो बाह्यशब्देन अष्टारः, मध्यशब्देन त्र्यस्रं, यतोहि अत्र मध्यशब्देन अष्टारः, बाह्यशब्देन अष्टारः, मध्यशब्देन त्रिकोणम् और तत्स्थानम् अर्चना तत्र बिन्दुः भविष्यति अन्तः। मध्यस्थानं केवलं त्रिकोणस्य अयमर्थः अष्टारेव शिन्यादिष्टकं मध्यत्रस्य तत्तद्देवतार्चनं सर्वेण पूर्णचक्रेण सर्वदा सर्वस्मिन्नपि पूजाकाल श्रीदेवीयुक्तेन अणिमादिसिद्धि महादेवतानन्दशक्तिचक्रोपेतेन पूजिता सती अणिमादिगुणान् अणिमादिमहाविभूत्यष्टकं तत्र भवति सारस्वतमपि प्राप्यते। एवं ऋजुविमर्शिन्यां शिवानन्दपरामृष्टश्चतुर्थः पटलः सम्पूर्ण। पंचमे कामतत्त्वविधिज्ञानं मोक्षतत्त्वपदावतिः सर्वं भवता मां प्रति ज्ञापितम्। इदानीं होमादि विधानं मत्कृते सूचितां। तत्र वाग्भव एकैकस्य बीजस्य आहत्य श्रीचक्रस्य यन्त्रादीनां मुद्रायाः प्रदर्शनं व्यासध्यानादिकं यदा योगिनी हृदये और तत्र आसीत् किस्मकृता तस्मिन् योगिनी हृदये पूजा संकेतं मंत्र संकेतं और पूजा संकेतं मंत्र संकेतं चक्र संकेतं विधि इत्याधिकृत्य सम्पूर्णं ज्ञापितं भवता। एवमेव यहापि मत्कृते ज्ञापितम्। इदानीं मन्त्राणां जपानुष्ठानादि प्रकारं मां ज्ञापयताम् इति भगवत्याः परमेश्वरः प्रार्थ्यते। अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सकतं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभास। नारायण। नमो नारायण। प्रणम्यन्ते स्वामीचरणः।